ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे भवामः। अच्सन्धौ अपि अस्माभिः प्रकृतिभावस्य आरम्भः गतपाठे कृतः वर्तते। गतपाठः अच्सन्धिप्रकरणस्य 51 पाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् पाठे वयं प्रकृतिभावप्रकरणस्य प्रथमं सूत्रम् अत्र पठितवन्तः। प्लुतप्रगृह्या अचिनित्यम् नाम एतद् ग्रन्थानुरोधेन यः प्रकृतिभावः आरब्धः, यत् प्रकृतिभावप्रकरणम् आरब्धं तस्य प्रथमं सूत्रम्। अन्यथा प्रकृतिभावविषयकाणि अन्यानि अपि सूत्राणि अष्टाध्यायीक्रमे इतः पूर्वम् अनन्तरं च पठितानि भवन्ति। अस्तु, तर्हि प्लुताः प्रगृह्याश्च वक्ष्यन्ते ते अचिपरे नित्यं प्रकृत्या स्युः इति तस्य अर्थः दृष्टः। प्लुतस्य प्रकृतिभावस्य प्रगृह्यसंज्ञकस्य च प्रकृतिभावस्य क्रमशः एकम् एकम् उदाहरणमपि दृष्टम्। एहि कृष्ण अत्र गौश्चरति इति हरि एतौ इति च क्रमशः द्वयोः अपि उदाहरणयोः प्लुतविधानं प्रगृह्यसंज्ञायाः च विधानम् अस्माभिः अग्रे पठिष्यते, अस्मिन्नेव प्रकरणे पठिष्यते इति उक्तमेव। ततः सूत्रे नित्यग्रहणस्य प्रयोजनं किम् इति चर्चा कृता। तस्य प्रयोजनम् एतदर्थं यत् हरि एतौ इत्यादिप्रयोगेषु अयमेव प्रकृतिभावः, अर्थात् प्लुतप्रगृह्या अचिनित्यम् इत्यनेन विधीयते यः प्रकृतिभावः स एव प्रकृतिभावः यथा स्यात्। अग्रिमं यत् सूत्रम् अस्माभिः पठिष्यते इको सवर्णे शाकल्यस्य ह्रस्वश्च सः प्रकृतिभावः यथा न स्यात्। तदर्थम् अत्र नित्यम् इति पदस्य ग्रहणं कृतम्। यतः हरि एतौ इत्यादिषु तत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्मै सूत्राय अवसरः विद्यते, परन्तु प्लुताश्रितः प्रगृह्याश्रितश्च यः प्रकृतिभावः तत्र नाम प्लुतस्य स्थाने नाम प्लुतस्य यः प्रकृतिभावः प्रगृह्यस्य च यः प्रकृतिभावः अचिपरतः विधीयते तत्र नित्यतया एव प्रकृतिभावः भवतु इको सवर्णे इत्यादिसूत्रेण इत्यनेन सूत्रेण यः प्रकृतिभावः विधीयते सः अत्र न भवतु। कुतः तस्य अत्र प्रवृत्तिः अनभीष्टा अस्ति इति चेत् तेन अत्र अग्रे कथितं खलु किम् इको सवर्णे इति ह्रस्वसमुच्चितो प्रकृतिभावः ह्रस्वसमुच्चितः मा भूत्। कः मा भूत्? प्रकृतिभावः न भवेत्। केन विधीयमानः प्रकृतिभावः न भवेत्? इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यनेन विधीयमानः प्रकृतिभावः न भवेत्। यतः तस्य सर्वाणि अपि निमित्तानि यानि यानि अपेक्षितानि भवन्ति तस्मै सूत्राय तानि सर्वाणि अपि तत्र हरि एतौ इत्यादिषु लभ्यन्ते। समीचीनम्। अतः हरि एतौ इत्यादौ नित्यतया एव प्रकृतिभावः भवतु इति। यतः वयम् अग्रे इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यत्र प्रकृतिभावपक्षे एकं रूपं द्रक्ष्यामः, तस्य ह्रस्वविधानमपि द्रक्ष्यामः,
पुनः अपरस्मिन् पक्षे तत्र सन्धिकार्यमपि द्रक्ष्यामः। सन्धिकार्यं प्रगृह्याश्रिते प्रकृतिभावे अर्थात् हरि एतौ इत्यत्र प्रगृह्यसंज्ञा खलु कृता। इदुदेद्विवचनं प्रगृह्यम्, अतः तादृशस्य प्रगृह्यस्य प्रकृतिभावः भवति अचिपरतः इति। यद्यपि तत् सूत्रं पठनीयम् अस्ति इति उक्तमेव, अतः तदर्थम् अत्र नित्यग्रहणं कृतं वर्तते। समीचीनं। यद्यपि सर्वत्र विभाषा गोः इत्यतः विभाषा इति अस्वरितत्वादेव नानुवर्तते इत्युक्तमेव, तथापि नित्यग्रहणम् इको सवर्णे इत्यादि प्राप्तेः निवारणाय इति अस्माभिः पठितं। तदनन्तरम् अस्माभिः इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्य सूत्रस्य तत्र आरम्भः कृतः। तेन सूत्रेण पदान्ताः इकः असवर्णे अचिपरे प्रकृत्या स्युः ह्रस्वश्च वा विकल्पेन इति अर्थः उच्यते। समीचीनं। तत्र एवं सूत्रार्थः अस्माभिः दृष्टः। तत्र सद्यः उदाहरणस्य तु अस्माभिः चर्चा न कृता वर्तते, उदाहरणं तु साधयिष्यते, परन्तु गतपाठे अस्माभिः केवलः सूत्रार्थः अपि च भाष्यकारस्य अभिप्रायः, सूत्रकारस्य अभिप्रायः चकारग्रहणार्थं कः वर्तते, सः अभिप्रायः ईषत् श्रुतः। नाम सूत्रे ह्रस्वश्च इति अन्ते च इति खलु श्रूयते। सः च इति पाठः, नाम सूत्रे तस्य पदस्य पाठः किमर्थः, एवं खलु। तर्हि तत्र उच्यते यत् भोः नाम प्रकृत्या इत्यस्य पदस्य अनुकर्षणार्थः चकारः आवश्यकः। नाम प्रकृत्यान्तः पादमव्यपरे इति यत् सूत्रं, तस्मात् सूत्रात् प्रकृत्या इत्यस्य पदस्य येन प्रकृतिभावः अयमर्थः लभ्यते। प्रकृत्या इत्यस्य पदस्य अनुवर्तनम् अत्र भवतु, तस्य पदस्य अत्र लाभः अर्थात् प्राप्तिः भवतु। एतदर्थं सूत्रे च इति ग्रहणं कर्तव्यम्, एवं खलु। यदि तत्र च इत्यस्य ग्रहणं न क्रियेत तर्हि पदान्तस्य इकः असवर्णे ह्रस्वः स्यात् इत्येव अर्थः लभ्येत, एवं खलु। तेन किं स्यात्, तेन ह्रस्वः यः विधीयते, समीचीनं, तस्य ह्रस्वस्य प्रकृतिभावः न स्यात्। यथा उदाहरणमत्र स्वीकरिष्यते अस्माभिः, चक्री अत्र इति। समीचीनं। चक्री अत्र इत्यत्र पदान्ते विद्यते चक्री इत्यत्र ईकारः। तर्हि च ग्रहणसामर्थ्यात् यदि प्रकृत्या इत्यस्य पदस्य अनुवर्तनं न क्रियेत तर्हि सूत्रम् इकः सवर्णे शाकल्यस्य ह्रस्वः एतावदेव खलु भवति। च ग्रहणसामर्थ्यात् प्रकृत्या इति यदनुवर्तते तस्य अत्र अनुवर्तनं न स्यात्। तेन चक्री अत्र इत्यत्र ह्रस्वविधानं तु स्यात्, परन्तु प्रकृतिभावः न स्यात्। अतः प्रकृतिभावाभावे केवलः यणेव अनन्तरं स्यात्। अस्माकं कृते अत्र रूपद्वयम् अपेक्षितं। चक्रि अत्र इति सन्ध्यभावयुक्तम् एकं रूपं,
चक्र्यत्र इति सन्धियुक्तम् एकं रूपम् अपरं च अपेक्षितम् अस्ति। समीचीनं। तर्हि एतदर्थं च इति सूत्रे पठनीयं पठितवान् च सूत्रकारः इति सूत्रकारस्य हृदयं, नाम सूत्रकारस्य अयम् अभिप्रायः च ग्रहणस्य कृते वर्तते इत्यर्थः। समीचीनम्। एतावान् विषयः अस्माभिः गतदिवसे चर्चितः। सोऽयं विषयः पुनः अत्र एतदर्थमुक्तः यतः अग्रे भाष्यस्य सिद्धान्तः यः अस्माभिः अधुना चर्च्यमानः वर्तते तदर्थं पूर्वं पठितस्य विषयस्य एकवारं पुनस्स्मरणं वा नितान्तम् अपेक्षितम् अस्ति। अन्यथा अग्रे भाष्यस्य यः सिद्धान्तः अस्माभिः अधुनैव पठिष्यते तस्य अवगमनं सम्यक्तया पूर्णतया वा न स्यात्। तदर्थम् इदानीं वयम् अत्सन्धिप्रकरणे प्रकृतिभावस्य द्वितीयं पाठम् आहत्य अत्सन्धिप्रकरणस्य अयं द्विपञ्चाशः पाठः भवति। 25तमः वा पाठः इदानीम् आरब्धः भवति। अस्तु, गतदिवसे व्याख्यायां गतपाठस्य अन्ते व्याख्यायां पङ्क्तिः एवम् आसीत्। अतः प्रकृत्या इत्यनुकर्षणार्थश्चकारः आवश्यकः इति सूत्रकारस्य हृदयम् इति। इदानीम् अग्रे कथयति भाष्यकारमतमाह इति। नाम भाष्यकारस्य मतम् अधुना आह अर्थात् कथयति इति। किं कथयति? अत्र ह्रस्वेति। मूले पश्यन्तु, पङ्क्तिं पश्यन्तु। अत्र ह्रस्वविधिसामर्थ्यादेव प्रकृतिभावे सिद्धे तदनुकर्षणार्थः चकारः न कर्तव्यः इति भाष्ये स्थितम्। भाष्यस्य अयम् अभिप्रायः। अस्याः पङ्क्तेः अहं सरलतया एकवारम् अर्थम् उक्त्वा ततः परं व्याख्यायां प्रविशामि। भाष्यकारः अत्र किं कथयितुम् इच्छति इति चेत्, भोः सूत्रे च इत्यस्य अपेक्षा एव नास्ति। भवता इको सवर्णे शाकल्यस्य ह्रस्वः एतावदेव यदि सूत्रं क्रियते तर्हि तावदेव पर्याप्तमस्ति। कुतः? यतोहि ह्रस्वविधिसामर्थ्यादेव, नाम चक्री अत्र इत्यत्र चक्री इत्यस्य ह्रस्वः करिष्यते किल। अतः तत्र ह्रस्वविधिसामर्थ्यादेव शाकल्यमते तत्र ह्रस्वविधानं प्रकृतिभावश्च सिद्धः खलु भविष्यति। अन्येषां मते पक्षे यण् अपि भविष्यत्येव। यदि ह्रस्वविधानं कृत्वा अपि तत्र नित्यतया प्रकृतिभावः, नाम तत्र प्रकृतिभावः ह्रस्वविधानानन्तरमपि यदि तत्र न स्यात्, ह्रस्वविधानं कृतं चक्रि अत्र इति लब्धं, ततः परं तत्र नित्यतया सन्धिकार्यमेव स्यात्, नाम चक्र्यत्र इत्येव स्यात्। चक्री अत्र इति सन्ध्यभावः यदि न स्यात् तर्हि ह्रस्वकरणं व्यर्थं स्यात् वा न वा? ह्रस्वविधानं कर्तव्यमेव तर्हि किमर्थं?
यणयुक्तं रूपं खलु अपेक्षितं भवतः कृते। तत्तु दीर्घे ईकारे सत्यपि लभ्यते एव खलु। चक्री अत्र इत्यवस्थायां यथा पूर्वं सुधी उपास्यः इत्यत्र सुध्युपास्यः इति सन्धियुक्तं रूपं लब्धं तद्वद् अत्रापि चक्री अत्र चक्र्यत्र इति प्रयोगः लभ्यते एव खलु। तर्हि ह्रस्वविधानस्य का वा आवश्यकता? ह्रस्वविधानं व्यर्थं खलु स्यात् इति चेत् नैव, ह्रस्वविधानं व्यर्थं न भवति। व्यर्थं सत् इदमेव ह्रस्वविधानं ज्ञापयिष्यति यत् ह्रस्वः यस्मिन् पक्षे तस्मिन् पक्षे तस्य ह्रस्वस्य सन्धिकार्याभावः भवति, अन्यथा ह्रस्वविधानं व्यर्थम्। अतः स्वांशे चरितार्थः अयं ह्रस्वः अथवा चरितार्थम् इदं ह्रस्वविधानं प्रकृतिस् एकस्मिन् पक्षे सन्ध्यभावं ज्ञापयेत्। यतः भवान् सूत्रकारः तत्र तत्र एवं रीत्या कञ्चन वचनं व्यर्थं कृत्वा तां विशिष्टां व्यवस्थां ज्ञापयत्येव खलु। अतः अत्र शाकल्यनामग्रहणपूर्वकं सूत्रं भवता रचितं सत्यं, तर्हि तत्र च ग्रहणं न करोति ह्रस्वविधानद्वारैव। एकस्मिन् पक्षे सन्ध्यभावः ज्ञापितः भविष्यति, यतः अन्यथा ह्रस्वविधानं तु व्यर्थं भविष्यति। अतः तस्य वैयर्थ्यम् एव इदं ज्ञापयति यद् अस्य वैयर्थ्यं नास्ति अत्र पक्षे। सन्धिकार्याभावः अर्थात् प्रकृतिभावः विवक्षितः इति। अतः ह्रस्वविधानेन एव तत्र प्रकृतिभावः सिद्धः भवति इति कृत्वा सूत्रे वृथा च ग्रहणं कृत्वा गौरवं न कर्तव्यम् इति भाष्यकारस्य मतम्। तदेव मूले उक्तम्, अत्र ह्रस्वविधिसामर्थ्यादेव प्रकृतिभावे सिद्धे तदनुकर्षणार्थश्चकारः। तदनुकर्षणार्थः नाम प्रकृत्या इति पदस्य आनयनाय च इति पठनीयः इति नास्ति। एवं खलु, तस्य अत्र अपेक्षा अस्ति इति नास्ति। अतः नाम अयं सिद्धान्तः भाष्ये स्थितः वर्तते इति दीक्षितः कथयति। नाम एषा वार्ता इदं वचनं मया न उच्यमानं वर्तते, परन्तु भाष्यकारेण एवं रीत्या तत्र स्वकीयं मतम् उपस्थापितम् अस्ति। अधुना आगच्छन्तु व्याख्यां प्रति। अत्र चकारः न कर्तव्यः। प्रकृत्या इत्यनुकर्षणस्य व्यर्थत्वात्, नाम प्रकृत्या इत्यस्य अत्र अपेक्षा एव नास्ति, नाम तस्य अनुवर्तनस्य अत्र अपेक्षा नास्ति। न च विहितस्य ह्रस्वस्य यणनिवृत्त्यर्थः सः इति वाच्यम्। तत्र कश्चन पक्षः उपस्थाप्यते। नाम यः ह्रस्वः विहितः अस्ति, चक्री अत्र इत्यत्र चक्री इत्यस्य ह्रस्वः विधीयते, समीचीनं। कुतः विधीयते? यतः सूत्रार्थस्य तत्र प्रवृत्तिः अस्ति खलु। पश्यन्तु, पदान्ताः इकः, चक्री इति एकं पदं वर्तते, तत्र मूलशब्दः कः? चक्रिन् इति। चक्रम् अस्य अस्ति इति चक्री, चक्रशब्दात् अत इनिठनो इत्यस्मात् इनि इति प्रत्ययः भवति, तस्य इन् अवशिष्यते। चक्र इन् यस्येति चैत्यनेन चक्र इत्यत्र विद्यमानः यः अकारः तस्य लोपः भवति। चक्र इन् चक्रिन्।
सम्यक्। ततः तस्मात् प्रथमाविभक्तेः एकवचने चक्री इति रूपं भवति। इदानीम् एतत् पदं सिद्धं वर्तते। अस्य पदस्य अन्ते इ इति अस्ति। अतः पदान्ते इक् लब्धः। तत्र इकारेण दीर्घस्यापि ग्रहणं भवति। यतः एतावता ग्रहणकशास्त्रमपि उपस्थितं भवति। षष्ठाध्यायस्य अयं प्रसङ्गः वर्तते। तस्मात् असवर्णः अच् अपि परतः अस्ति। अत्र इत्यस्य अ, चक्री अत्र इत्यवस्थायां प्रकृत्या स्युः, नाम प्रकृतिभावः तत्र भवति इति। ह्रस्वश्च वा इत्युच्यते, अपि च तस्य ह्रस्वोऽपि भवति। समीचीनं। तत्र कथयन् अस्ति, अत्र पूर्वपक्षम् उपस्थापयन् किं कथयति पश्यन्तु। न च विहितस्य ह्रस्वस्य यणनिवृत्त्यर्थः सः इति वाच्यं। कः सः? सः चकारः। यतः भाष्यकारस्य मतं किं? चकारः न कर्तव्यः, तद्विनापि कार्याणि सिद्ध्यन्ति। अतः विहितस्य ह्रस्वस्य, नाम चक्रि अत्र इति यः ह्रस्वः विहितः, चक्रि इ इति, चक्रि इत्यत्र इ इति ह्रस्वः यः श्रूयते इत्यर्थः, इग्रूपः। तर्हि ह्रस्वस्य यणनिवृत्त्यर्थः, नाम तस्य यण न भवतु एतदर्थं सः चकारः सूत्रे आवश्यकः इति यदि भवता उच्यते तथा न वक्तव्यं। कुतः? अग्रे कथयति। ह्रस्वविधिसामर्थ्यादेव यणः निवृत्तिसिद्धेः। यतः ह्रस्वविधिसामर्थ्यादेव यणः निवृत्तिः सिद्धा भविष्यति शाकल्यमते। अन्येषां मते न। अतः पक्षे यणपि भविष्यति वा न वा? कथयति अन्यथा यणमेव विदध्यात्। यदि सर्वथा अत्र यण एव अपेक्षितः अभविष्यत् तर्हि ह्रस्वविधानं कुतः अकरिष्यत्? तर्हि यणः एव विधानम् अकरिष्यत्, परन्तु तथा तु न कृतवान्। ह्रस्वविधानं कथयति। अतः ह्रस्वविधिसामर्थ्यादेव अत्र अस्माभिः प्रकृतिभावः अर्थात् सन्धिकार्यभावः अवगन्तव्यः इत्यर्थः। कथयति अग्रे। अतः प्रकृत्या इति अनुकर्षणार्थः चकारः न कर्तव्यः इति भाष्ये स्थितम् इत्यर्थः। अतः वृथा गुरुभूतं गौरवयुक्तम् अर्थात् गौरवयुक्तं कार्यं न कर्तव्यम्। गुरुभूतम् अर्थात् गौरवयुक्तं कार्यं न कर्तव्यं प्रकृत्या इति आनयं। तदनन्तरं प्रकृतिभावः उपस्थापनीयः इति ऋषिः पतञ्जलिः कथयति। अग्रे कथयति चक्री अत्र इति ह्रस्वसमुच्चितप्रकृतिभावपक्षे रूपं। मूले तत्र उपरि प्रदत्तम् अस्ति, पश्यन्तु। चक्री अत्र, अत्र आदौ मूलस्थितिः का आसीत्? चक्री अत्र। तत्र ह्रस्वसमुच्चितः, नाम आदौ ह्रस्वः भवति, तदनन्तरं तत्र प्रकृतिभावः भवति, अथवा ह्रस्वविधिसामर्थ्यात् प्रकृतिभावः भवति। सूत्रकारमतानुसारं तु आदौ ह्रस्वः भवति, ततः प्रकृतिभावः भवति, अथवा आदौ प्रकृतिभावः भवति, ततः ह्रस्वः भवति इति वक्तव्यं सूत्रार्थानुरोधेन। कथयति अग्रे तदभावपक्षे तु यणि, नाम यदा प्रकृतिभावः न भवति, प्रकृतिभावाभावे यण भवति, यणि सति चक्र्यत्रेति इति रूपम्, अर्थात् यणसन्धिः भवत्येव इति। समीचीनम्। अपि च इदम् अवधानं कर्तव्यं, चक्री इति पृथक् पदम् अस्ति, अत्र इति च पृथक् पदं वर्तते। अतः तत्र समस्तपदम् इदं नास्ति। यथा सुध्युपास्यः तद्वत् इदं समर्थपदं नास्ति।
क्षन्तव्यः, समस्तपदं नास्ति। समर्थत्वं तु वर्तते एव, समस्तपदत्वं नास्ति। पृथक् पृथक् पदद्वयं वर्तते, परन्तु तत्रापि शाकल्यमते प्रकृतिभावः ह्रस्वः च भवति, सन्धिकार्यं न भवति। अन्येषां मते तु सन्धिकार्यम् अपि भवति इति कश्चन नियमः अत्र अस्माभिः ज्ञायते, पठ्यते। अग्रे कथयति, न च अत्र ककारस्य क्व चक्र्यत्र इत्यत्र पश्यन्तु। न च अत्र ककारस्य स्कोः संयोगाद्योरन्ते च इति किञ्चन सूत्रं वर्तते। यद्यपि वयम् एतत् सूत्रम् अग्रिमेषु प्रकरणेषु पठिष्यामः, परन्तु यदि भवतां पूर्वज्ञानं किञ्चित् वर्तते तर्हि तदनुसारं भवन्तः एतं विचारमपि अवगन्तुं शक्नुयुः एव। स्कोः संयोगाद्योरन्ते च इति सूत्रं किं कथयति, तत्र अवधानं कर्तव्यम्। तेन उच्यते, पदान्ते झलि च परे, नाम पदस्य अन्ते अथवा झल् परतः भवति तदा यः संयोगः, समीचीनं, तदाद्योः सकारककारयोः लोपः स्यात्। नाम पदान्ते अथवा झलिपरतः यः संयोगः भवति, संयोगः कः भवति इति वयं जानीमः। समीचीनं। ततः नाम पदान्ते झलि च परतः यः संयोगः वर्तते, तस्य संयोगस्य आदौ यदि ककारः भवति, यदि वा सकारः भवति, स्कोः यदि सकारः भवति, यदि वा ककारः भवति, तर्हि तस्य लोपः भवति। तद्वयम् अग्रिमेषु प्रकरणेषु सोदाहरणं पठिष्यामः। भृज्जौ, भृज्जः इत्यादीनि तत्र उदाहरणानि भवन्ति। भवतु, प्रकृते किं कथयति पश्यन्तु। भवद्भिः सामान्येन स्कोः संयोगाद्योरन्ते च इत्यस्य सूत्रार्थः श्रुतः। यदि पूर्णतया अयं विचारः अवगन्तव्यः तर्हि पुस्तकम् उद्घाट्य सूत्रार्थं पुरतः एव स्थापयन्तु, अत्र च तुलनां कुर्वन्तु, विचारे सङ्गमनं कुर्वन्तु इत्यर्थः। पुनः पश्यन्तु पङ्क्तिं। न च अत्र ककारस्य स्कोः संयोगाद्योः इति लोपः शङ्क्यः। कुत्र? चक्र्यत्र इत्यत्र। यणः अनन्तरं यणवस्थायां चक्र्यत्र इत्यत्र अयं विचारः क्रियमाणः वर्तते। किमुच्यते? स्कोः संयोगाद्योः इति लोपः शङ्क्यः। कुतः? अग्रे कथयति। नाम सः लोपः न भवति। कुतः? पश्यन्तु, चक्र्यत्र इत्यत्र आदौ लोपप्राप्तिं पश्यन्तु। ककारं पश्यन्तु, आनुपूर्वीमादौ वदन्तु कथम् अस्ति आनुपूर्वी। च अनन्तरं क अस्ति, समीचीनं। क अनन्तरं क य, क्षन्तव्यः, र य, अनयोः संयोगः वर्तते, समीचीनं। तत्र ककारः यः वर्तते, पुनः पश्यन्तु, सः संयोगादिः अस्ति। नाम र य, च क र य अत्र एवमस्ति खलु। अतः स्कोः संयोगाद्योरन्ते च इत्यनेन अत्र ककारस्य लोपः स्यात् इति पूर्वपक्षी शङ्कते। तथा चेत् चक्र्यत्र इति रूपं भविष्यति वा? न भविष्यति। किं भविष्यति? चर्यत्र। ककारः एव निर्गतः यदि मध्यभागात्, तर्हि चर्यत्र इति रूपं भविष्यति। तत्तु अनिष्टं। परन्तु भवता अयं यः लोपः अत्र शङ्कितः, सः न शङ्क्यः। कुतः? उपायं कथयति अग्रे। शृणु, उपायं शृणु इति अभिप्रेत्य अग्रे कथयति। नाम सः उपायः भवता स्वयमपि पठितः वर्तते, अतः तस्य उपायस्य विनियोगस्थलम् इदानीम् उपस्थितं वर्तते। अतः पश्यतु, कः उपायः कथयति। अचः परस्मिन् इति यणः स्थानिवत्वेन अच्त्वेन
पदान्तसंयोगाभावात् इति। तत्र चक्री अत्र इत्यवस्थायाम् इ इत्यस्य स्थाने य इति खलु विहितः। चक्री अत्र इ इत्यस्य स्थाने य इति खलु विहितः। यदा य तत्र आगतः तदा एव रेफयकारयोः संयोगः सम्पन्नः। यदि सः यः यण् द्वारा लब्धः वर्तते, सः यदि स्थानिवद्भावेन अकारधर्मं प्राप्नोति तर्हि पदस्य अन्ते, नाम चक्री इति पदस्य अन्ते संयोगः एव न लप्स्यते। तर्हि य इति स्थानिवद्भावं यदि प्राप्तवान् तर्हि तत्र अकारः अस्ति। तर्हि स्थितिः कथं भविष्यति? अकारः न, ईकारः। यथा ई स्थाने खलु य विहितः वर्तते, तर्हि तत्र ई आगमिष्यति। तर्हि आनुपूर्विः कथम् अस्माभिः ज्ञाता भविष्यति? क र ई। एवं तर्हि ककारानन्तरं तत्र स्थानिवद्भावेन संयोगः न लप्स्यते। यः स्थानिवद्भावाभावे रेफयकारयोः मध्ये लभ्यमानः आसीत्। समीचीनम्। अतः अत्र ककारानन्तरं संयोगः न लभ्यते। अयं ककारः संयोगादिः न भवति। अतः स्कोः संयोगाद्योरन्ते च इत्यस्य सूत्रस्य अत्र प्रवृत्तिः अपि न भवति इति। किञ्च अचः परस्मिन् इत्यस्य कथमत्र प्रवृत्तिः पश्यन्तु। तस्य सूत्रार्थं स्मरन्तु। किं तेन उच्यते? परनिमित्तः अजादेशः अत्र इत्यत्र अनिमित्तः अजादेशः, नाम ई स्थाने विहितः यः य इति आदेशः, सः य आदेशः स्थानिवत् स्यात्, नाम ईवत् स्यात्। पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। पूर्वत्वेन दृष्टः कः विधिः? स्को संयोगाद्योरन्ते च इत्यनेन ककारस्य लोपविधिः इत्यर्थः। अतः स्थानिवद्भावं यदा प्राप्तं, स्थानिवद्भावेन यदा यकारे ई धर्मः प्राप्तः, तदा अत्र संयोगपरकत्वाभावात् ककारस्य स्कोः संयोगाद्योरन्ते च इत्यनेन लोपः अपि न भवति। एतमाशयम् आदाय एव उक्तवान्। अचः परस्मिन् इति यणः स्थानिवत्वेन अच्त्वेन पदान्तसंयोगाभावात्। किं? पूर्वमन्वयः अस्ति। लोपः न शङ्क्यः, न च अत्र लोपः शङ्क्यः इत्यर्थः। केन? स्कोः संयोगाद्योरन्ते च इत्यनेन। अहं विश्वसिमि यत् एषा पङ्क्तिः नूनमेव अस्माभिः अवगन्तुं शक्यते। कुतः? यतः अतीव सूक्ष्मतया वयं तत्र स्थानिवद्भावव्यवस्थां पठित्वा आगताः स्मः। समीचीनम्। एषा च व्याख्यातुः काचिद् विशिष्टा शैली श्लाघ्या। का? पठितान् विषयान् तत्र तत्र आनीय उपस्थाप्य स्मारयति। एवं खलु? अतः तेन अस्माभिः पठितः यः विषयः, सः च विषयः दार्ढ्यं याति। तस्य विषयस्य दृढतया अस्माकं बुद्धौ अवस्थितिः भवति। समीचीनं भवतु। नाम अग्रे गच्छामः। अग्रे किं कथयति? इदानीं पठिष्यमाणं विषयं किञ्चित् योजयन्नस्ति अत्र। पठितं विषयमपि स्मारितवान्, अग्रे पठिष्यते तस्यापि बीजानि बुद्धौ उत्पादयन्नस्ति। अतः तद् अग्रे श्रोतव्यं, यावत् शक्यम् अवगन्तुं यत्नः कर्तव्यः। अन्यथा अनुपदमेव मूले अग्रिमेषु प्रकरणेषु इतः अग्रे विचारः स्फुटः भविष्यति, यत् अग्रिमपङ्क्त्या उच्यमानः अस्ति विचारः। कथयति? न च पूर्वत्रासिद्धेन स्थानिवत् इति।
स्कोः संयोगाद्योरन्ते च इति यः विधिः अधुना अस्माभिः श्रुतः सः विधिः त्रैपादिकः भवति। तर्हि तत्र नाम पूर्वत्रासिद्धे इत्यस्य अधिकारे भवति इत्यर्थः। त्रिपादी सा त्रिपादी। त्रिपाद्याः विषये एकः नियमः अस्ति। किं? पूर्वत्रासिद्धेन स्थानिवत् नाम पूर्वत्रासिद्धे स्थानिवद्भावः न भवति इति तन्निषेधः शङ्क्यः। नाम यदि भवान् पूर्वपक्षी पुनरपि एवं वदति, भोः भवता या युक्तिः अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावम् आदाय प्रदर्शिता, नाम स्कोः संयोगाद्योरन्ते च इत्यस्य चक्रेतर इत्यत्र निवृत्तिः या दर्शिता युक्त्या तन्न सम्भवति। कुतः? यतः पूर्वत्रासिद्धे तु स्थानिवद्भावः एव न भवति। नाम त्रिपाद्याः विषये स्थानिवद्भावः एव न भवति इति कश्चन नियमः अस्ति। अतः तत्र तु स्थानिवद्भावस्य निषेधः उच्यते। अतः पूर्वपक्षिणा भवता इदमपि यदुच्यमानम् अस्ति तदपि न शङ्क्यं। कुतः? कथयति। तस्य दोषः संयोगादिलोपलत्वणत्वेषु, नाम तस्य दोषः नाम स्थानिवद्भावनिषेधः यः त्रिपाद्याम् उक्तः अथवा पूर्वत्रासिद्धे उक्तः, तस्य सः दोषः वर्तते। केषु केषु प्रसङ्गेषु? संयोगादिलोपप्रसङ्गे, लत्वप्रसङ्गे, अणत्वप्रसङ्गे। अर्थात् पूर्वत्रासिद्धे स्थानिवद्भावनिषेधः एतत् स्थलत्रयं विहाय वक्तव्यः। किं तत् स्थलत्रयं? संयोगादिलोपः इति एकः। यथा स्कोः संयोगाद्योरन्ते च इति अस्माभिः दृष्टमेव। तदनन्तरं लत्वविधिः। प्रथमः विधिः संयोगादिलोपविधिः, द्वितीयः विधिः लत्वविधिः, तृतीयः विधिः अणत्वविधिः। तत्र तत्र तु पूर्वत्रासिद्धेऽपि स्थानिवद्भावः भवति इति वचनम् एकम् अग्रे वार्तिकरूपेण पठिष्यते। अतः भवता पूर्वत्रासिद्धेन स्थानिवत् इति यदि ज्ञातं तर्हि तत्रैव तस्य दोषः संयोगादिलोपलत्वणत्वेषु इत्यपि जानातु। समीचीनं। यद्यपि अङ्गीकुर्मः संयोगादिलोपः चक्रेत्र इत्यत्र नापेक्षितः, तथापि तस्य युक्त्या वारणं कृतं खलु अस्माभिः अचः परस्मिन् पूर्वविधौ इत्यनेन। अतः सः पक्षः भवता अङ्गीकर्तव्यः। आम्, संयोगादिलोपपक्षे पूर्वत्रासिद्धे न स्थानिवत् इति तु यदुच्यमानं वर्तते तस्य तु प्रयोजनं स्थलान्तरे वर्तते। तच्च स्थलं किं? तद् अग्रे अनुपदमेव मूले स्पष्टं भविष्यति इत्यर्थः। एवञ्च अनया एकया पङ्क्त्या अत्र वचनद्वयं शास्त्रीयम् एतद् वार्तिकत्वेन पठिष्यते अग्रे। किं? पूर्वत्रासिद्धेन स्थानिवत् अपि च तस्य दोषः संयोगादिलोपलत्वणत्वेषु इति। एतद्वचनद्वयं पठिष्यमाणं यद्वर्तते तस्य वचनद्वयस्य अस्माकं मनोभूमौ ईषदिव परिचयात्मकरूपेण बीजानि उत्पादितवान् व्याख्याता। एषा अपि व्याख्यातॄणां काचित् विशिष्टा शैली श्लाघ्या। वस्तुतः व्याख्याता सः एव यः अध्येतुः समग्ररूपेण मानसिकं विकासं विषयावबोधं कारयितुं सर्वविधं यत्नं करोति। एवं खलु? सः व्याख्याता कीदृशोऽपि वा भवतु, ग्रन्थस्य व्याख्याता व्याख्यातुः अपि व्याख्याता, तस्यापि व्याख्याता अग्रे कक्षायाम् उपविष्टः एकः अध्यापकः अपि अन्तिमः व्याख्याता भवति। अतः सर्वस्यापि व्याख्यातुः अयं नितान्तं
कश्चन अपेक्षितः अंशः यत् सः नितान्तं बुद्धिकौशलं प्रकटय्य अध्येत्रे सर्वविधसौकर्यं परिकल्प्य शास्त्रज्ञानं कारयेत् इति भवतु नाम इति एतावान् विशेषः एतावत्पर्यन्तं कश्चन अस्माभिः पठितः। अधुना यद्यपि व्याख्यात्रा तत्र वार्तिकस्य आरम्भः क्रियमाणः वर्तते, परन्तु मूले तावत् एकं प्रत्युदाहरणम् उक्तम् अस्ति। वयं तत्प्रत्युदाहरणं चिन्तयामः। किं कथयति? पदान्ताः किं, पदान्ताः इति किं? तत्र एङ्गः पदान्तादति इत्यस्मात् पदान्तात् इति स्वीकृतं खलु? तच्च अत्र प्रथमान्ततया तस्य विपरिणामः स्वीकृतः नैव। एङ्गः पदान्ताः इत्यतः पदान्तात् इत्यनुवर्तते, तच्च षष्ठ्यन्ततया विपरिणम्यते। सम्यक् सम्यक्। तस्य न पदान्ताः ये सन्ति इकः तेषां ह्रस्वः भवति इत्यर्थः, अथवा ते ह्रस्वाः भवन्ति इत्यर्थः। नाम षष्ठ्यन्ततया तस्य विपरिणामः वर्तते, परन्तु षष्ठ्यर्थस्फोरकसूत्रार्थः एव मूले कृतः वर्तते। मूले तु प्रथमा दृश्यते, पश्यन्तु। प्रकृत्या इकः पदान्ताः इकः असवर्णे अचिपरे प्रकृत्या स्युः ह्रस्वश्च, अर्थात् अभिप्रायः कः? नाम पदान्ताः इकः ये वर्तन्ते तेषां पदे विद्यमानानाम् इति षष्ठी, इकाम् इति षष्ठी ह्रस्वः भवतु इत्युच्यमानं वर्तते। समीचीनम्। अतः सूत्रार्थकरणसमये पदान्ताः इति किम्? अर्थात् एङ्गः पदान्तादतिति सूत्रात् पदान्ताः इति तत्र या अनुवृत्तिः स्वीक्रियते सा अनुवृत्तिः किमर्था, तस्याः अनुवर्तनस्य किं प्रयोजनं वर्तते इति पृच्छ्यते। एवं खलु? तर्हि तत्र उच्यते गौर्यौ इति। यदि पदान्ताः इति न स्वीक्रियेत तर्हि गौर्यौ इत्यस्मिन् पदे अपि ह्रस्वः प्रकृतिभावश्च भविष्यति। कथं? का स्थितिः अस्ति गौर्यौ इत्यत्र? सप्तमी विभक्तिः अस्ति। गौरी इति शब्दः स्वीक्रियते, तस्मात् ङि इति प्रत्ययः भवति। ङि इत्यस्य इ अवशिष्यते, यद्यपि तस्य स्थाने आमादयः आदेशाः भवन्ति। नैव, एतद् द्विवचनम् अस्ति। अस्तु अस्तु, द्विवचनं गौर्यौ। गौरी औ इति प्रथमा द्विवचनं, सप्तमी नास्ति, प्रथमा विभक्तेः द्विवचनम् इदं भवति। तर्हि अत्र गौरी औ इत्यवस्थायां गौरी इति अस्ति प्रातिपदिकं। समीचीनम्। अत्र विद्यमानः अन्त्यः वर्णः यः अस्ति सः इक् प्रत्याहारे तु अन्तर्भवति, अङ्गीकुर्मः ई इति। तत्र ह्रस्वेन दीर्घस्यापि ग्रहणत्वात्। परन्तु सः पदस्य अन्ते नास्ति। पदस्य अन्ते यः अस्ति सः अस्ति औ, गौर्यौ। यतः प्रकृतिप्रत्यययोः समुदायस्य नाम पदं सुप्तिङन्तं पदम् इति वचनात्। तर्हि सूत्रे यदि पदान्ताः इति नोच्येत, एङ्गः पदान्तादति इत्यतः अनुवर्तनं विधाय, अनुवर्तनं स्वीकृत्य पदान्ताः इति नोच्येत, तर्हि गौरी औ इत्यादिषु यः ईकारः पदान्ते नास्ति तस्यापि ह्रस्वः प्रकृतिभावश्च स्यात्। तेन गौरी औ
इत्यपि एकम् अनिष्टं रूपं स्यात्। रूपं तु तत्र गौर्यौ इत्येव अपेक्षितम् अस्ति। अतः गौर्यौ इत्येव स्यात्, गौरी औ इति ह्रस्वसमुच्चितः प्रकृतिभावः यथा न स्यात् तदर्थं तत्र सूत्रार्थकरणसमये एङ्गः पदान्तादत् इत्यतः पदान्तात् इति स्वीकृत्य पदान्ताः इत्युच्यते। अर्थात् एते इकः पदस्य अन्त्याः एव अपेक्षिताः, प्रातिपदिकादीनाम् अन्त्यास्तु न। यथा चक्री अत्र तद्वत्। अतः गौर्यौ इत्यत्र प्रकृतिभावः ह्रस्वो वा न भवति इति अस्य प्रत्युदाहरणस्य अस्ति विशेषः। एवं खलु। इदानीं वयम् अग्रे यद्वार्तिकम् अस्ति उच्यमानं तद्वार्तिकं द्रक्ष्यामः। वार्तिकम् एवमस्ति, न समासे इति। तत्र वार्तिके द्वे पदे स्तः, न इत्येकं, समासे इति चापरम्। कथयति व्याख्याता, वार्तिकमेतत् नाम इदं वार्तिकम् अस्ति। वार्तिकं च किं भवति इति वयं जानीमः। ऋलुवर्णयोः मिथः सावर्ण्यं वाच्यम् इत्यत्रैव उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तच्छास्त्रं वार्तिकमाहो वार्तिकज्ञाः विचक्षणाः इति अस्माभिः व्याख्यायि। अर्थं कथयति, वार्तिकस्य अर्थं कथयति, व्याख्याता कथयति। पश्यन्तु कथं कथयति। समासे उक्तशाकलविधिर्न भवति इत्यर्थः। नाम समासावस्थायाम् अयं शाकलविधिः न भवति। कः शाकलविधिः? इको सवर्णे शाकल्यस्य ह्रस्वश्च इति विधिः समासे न भवति इति। तत्र उदाहरति। वाप्यश्व इति, वाप्यश्वः इति उदाहरणं दत्तं। कथयति, विग्रहं कथयति। वाप्याम् अश्वः इति विग्रहः। अलौकिकविग्रहः कथं? वापि ङि, वापी ङि अश्वसु। कथयति, शौण्डादेः आकृतिगणत्वात् सुप्सुपेति वा समासः। नाम सप्तमी समासः वक्तव्यः। सप्तमी समासो नाम सप्तमी तत्पुरुषसमासः अत्र वक्तव्यः। केन सूत्रेण वक्तव्यः? सप्तमी शौण्डैः इत्यनेन वक्तव्यः। परन्तु शौण्डादिगणे अश्वशब्दः न खलु दृश्यते। यतः सप्तम्यन्तस्य यैः शब्दैः सह समासः भवति ते शब्दाः तु शौण्डादिगणे परिगणिताः खलु वर्तन्ते। तर्हि अश्वशब्दः तत्र न दृश्यते, तर्हि कथं समासः इति चेत् सः आकृतिगणः। आकृतिगणश्च कः भवति इति अस्माभिः शकन्ध्वादिषु पररूपं वाच्यम् इति सूत्रपठनवेलायां विस्तरेण ज्ञातं पठितं। समीचीनम्। एवं तर्हि शौण्डादिगणे आकृतिगणत्वात् अश्वशब्दस्य तस्मिन् गणे अन्तर्भावः कर्तव्यः। अतः सप्तमी शौण्डैः इत्यनेन वाप्यश्वः इत्यत्र समासः वक्तव्यः इति एकः मार्गः। अपरः मार्गः कः? सुप्सुपेति वा समासः। अर्थात् यथा भूतपूर्वः नैकधा इत्यादि निरूपाणि इत्यादि समस्तरूपाणि अथवा इत्यादिषु रूपेषु तत्र समास उच्यते। कः समासः? केवलसमासः। विशेषसंज्ञा विनिर्मुक्तः केवलः इति पठिष्यते अग्रे। यस्य विशिष्टा या कापि संज्ञा न भवति सः केवलसमासो भवति। अतः
तादृशोऽयं केवलसमासः अपि अत्र भवितुमर्हति वाप्यश्वः इत्यत्र। अयं तु समासविचारः। अस्माकं प्रकृते प्रचलति यः विचारः स तु भिन्नः। एवं खलु। अतः न समासे इति वचनानुरोधेन वाप्यश्वः इत्यत्र वापि अश्व इत्यनयोः समासे जाते अयं ह्रस्वसमुच्चितः प्रकृतिभावः वैकल्पिकः भवितुं नार्हति। अन्यथा वापि अश्व इति वापि अश्वः इत्यपि एकम् अनिष्टं रूपं लप्स्यते। समासे तु नित्यमेव वाप्यश्वः इत्येव सन्धियुक्तं रूपम् अपेक्षितम् अस्ति। एवमेव सुध्युपास्यः इत्यत्रापि जानन्तु। तत्र सर्वम् अस्ति। इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्य कृते यद्यदपेक्षितं तत्र सर्वम् अस्ति। यतः तत्रापि पदद्वयस्य तत्र समासः वर्तते। एकं पदं सुधिः, अपरं पदम् उपास्य इति। तर्हि तत्र प्रकृते अपि वापि एकं पदम् अश्व इति एकं पदं यथा तद्वत् तत्रापि सुधिः उपास्य तथापि तत्र शाकल्यविधिः न प्रवर्तते। नाम अयं शाकल्यह्रस्वः इको सवर्णे शाकल्यस्य ह्रस्वश्च इति न भवति। अन्यथा सुधि उपास्य इति अनिष्टः प्रयोगः लब्धः भवति स्म। अत एव समासे वार्तिककारेण अतीव विचिन्त्य न समासे इत्युक्तम्। समीचीनम्। इति अयम् एतावान् विशेषः एतत् वार्तिकगतः भवति। इदानीं वयम् अग्रिमं वार्तिकं पठामः। अग्रे अस्ति सिति च इति। यद्यपि भाष्ये इदम् एकमेव वार्तिकम् अस्ति। किं न समासे सिति च तद्भाष्ये तत्र सिन्नित्यसमासयोः शाकलप्रतिषेधः एवं रीत्या इदं वार्तिकं पठ्यते। अचिरेण एकवार्तिकरूपेण अपि तत्र मूले व्याख्यायाः मूले व्याख्यात्रापि चर्चा करिष्यते तद्विषये। परन्तु भवन्तः चिन्तयन्तु, भवन्तः अवधानेन यदि पश्यन्ति कौमुद्यामपि मूले अस्य वार्तिकद्वयस्य सङ्ख्या अपि समाना लिखिता अस्ति। 3, 6, 8, 4 इति सङ्ख्या वर्तते न समासे इत्यस्य। एषा एव सङ्ख्या सिति च इत्यस्यापि वर्तते 3, 6, 8, 4 इति। एवं खलु। अतः वार्तिकद्वयम् अस्मत्सौकर्यार्थम् अथवा भाष्यसिद्धान्तं पुरस्कृत्य, भाष्यसिद्धान्तः कश्चन अत्र विवक्षितः अस्ति अस्य ग्रन्थकारस्य, अथवा ग्रन्थकारेण भाष्यस्य सिद्धान्तः कश्चन अत्र विवक्षितः अस्ति। अतः तत्र भाष्ये उक्तम् अथवा वार्तिककारेण उक्तम् एकमपि वार्तिकं विभज्य कथयन् अस्ति अत्र समानया सङ्ख्यया। न समासे इति सिति च इति च। न समासे इति तु अस्माभिः वार्तिकं पठितम्। अधुना सिति च इति पश्यामः। सिति च इत्यत्र द्वे पदे स्तः। सिति इति एकं पदं भवति, च इति पदान्तरं भवति। तत्र सिति इत्यत्र सप्तमी विभक्तिः भवति, च इति अव्ययपदं भवति इति ज्ञायते। सिति इत्यत्र मूलशब्दः सित् इति भवति। तस्य विग्रहं कथयति व्याख्याता, तत्र पश्यन्तु।
सकारः इत् यस्य सः सित्। एवं खलु? केषाञ्चन प्रत्ययानां वा आदेशानां वा आगमानां वा सकारः अपि अनुबन्धः भवितुम् अर्हति। अचिरेण वयमपि प्रस्तौष्यमाणे उदाहरणे द्रक्ष्यामः तं सकारम् इतसंज्ञकम्। अतः सकारः इत् यस्य सः सित्, तस्मिन् परे सिति इत्यनेन सह अर्थः लभ्यते। कः? तस्मिन् परे। तस्मिन् कस्मिन् परे? तस्मिन् सिति परे, नाम यः सित् वर्तते सः यदा परतः भवति तदा इत्यर्थः। किं कथयति? तस्मिन् परे उक्तः शाकलविधिर्न भवति इत्यर्थः। कश्चन सित् परतः भवति यदि, तर्हि तादृशः यदा सित् अथवा सिदन्तः कश्चन परतः भवति, ततः पूर्वं यदि शाकलविधिः यः उक्तः अस्ति, शाकल्यमते यः ह्रस्वविधिः उक्तः वर्तते, सः ह्रस्वविधिः न भवति। न समासे इति वार्तिकात् न इत्यपि अत्र अनुवर्तनीयम्। यदा तु एकमेव वार्तिकम् इदं कथ्यते, तत्र तु न इति स्वयमेव सम्बध्यते। भवतु उदाहरणं वर्तते पार्श्वम् इति साधनीयमस्ति। उदाहरणं कथयति, तत्र पर्शुशब्दस्य आदौ अर्थं कथयति। पर्शुः पार्श्वास्थि, नाम पार्श्वभागे विद्यमानानि यानि अस्थीनि भवन्ति तानि। अग्रे इतोपि अर्थस्पष्टीकरणं कुर्वन् कथयति, पर्शूनां समूहः पार्श्वम् इति भवति। अपि च पर्शुः कः भवति? पार्श्वास्थि, नाम अस्माकं शरीरस्य पार्श्वभागे यत् अस्थि भवति तद् उच्यते पर्शुः इति पुल्लिङ्गे। तेषां पर्शूनां समूहः यः भवति सः भवति पार्श्वम् अथवा पार्श्वम् इति नाम्ना सः समूहः व्यवह्रियते। समीचीनं। रूपम् इदमेव साधनीयमस्ति। अस्मिन्नेव उदाहरणे अस्माभिः चिन्तनं कर्तव्यमस्ति। कस्मिन्? पार्श्वम् इत्यस्मिन्। तत्र अग्रे कथयति, पर्श्वाणस्वक्तव्यः, नाम कथं पार्श्वम् इत्यस्मिन् शब्दे कथं पदान्ते इक् लभ्यते, कथञ्च ततः परतः सित् प्रत्ययः लभ्यते इति एतदर्थं पार्श्वम् इत्यस्य शब्दस्य व्युत्पत्तिं कथयन्नस्ति अस्माकं बोधाय व्याख्याता। किं कथयति? पर्श्वाणस्वक्तव्यः इति किञ्चन वार्तिकं भवति। नाम पर्शु इत्यस्मात् शब्दात् उकारान्तात् यस्य च अन्ते इक् अस्ति इति अवधानं कुर्वन्तु। तस्य समूहः इत्यस्मिन् अर्थे णस् इति प्रत्ययः भवति। का स्थितिः जायते? पर्शु णस्, णसि सकारस्य इतसंज्ञा भवति, णकारस्यापि इतसंज्ञा भवति, अ इत्यवशिष्यते। पर्शु अ, णस् णित् अस्ति इति कृत्वा तद्धितेष्वचानादेः इत्यनेन सूत्रेण पर्शु इत्यस्मिन् शब्दे यः आदिः अच् वर्तते, पकारोत्तरवर्ती अकारः, तस्य वृद्धिः भवति। का स्थितिः जायते? पार्शु अ। पार्शु अ इत्यवस्थायां यणादेशः भवति। समीचीनम्। ऊ स्थाने व इति भवति।
तर्हि किं लभ्यते? पार्श्व पार्श्व सु अं पूर्वरूपादिकं कृत्वा पार्श्वम् इति रूपं सिद्धं भवति। समीचीनम्। इतः अग्रे यः विचारः एतत् शब्दसम्बद्धः वर्तते तं विचारं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्य तावत् अत्रैव वयम् अस्य पाठस्य उपसंहरणं कुर्वन्तः स्मः। पार्श्वम् इति शब्दमादाय प्रकृतवार्तिकञ्च आदाय वयम् अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इत्येवं तत्र अच्सन्धिप्रकरणस्य 52 पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।